पृथक्त्वेन तु यज्ञानम्। पृथक्त्वेन तु यज्ञानम्। नानाभावान् पृथग्विधान्। नानाभावान् पृथग्विधान्। वेत्ति सर्वेषु भूतेषु। वेत्ति सर्वेषु भूतेषु। तज्ज्ञानं विद्धि राजसम्। तज्ज्ञानं विद्धि राजसम्। यत्तु कृत्स्नवदेकस्मिन्। यत्तु कृत्स्नवदेकस्मिन्। कार्ये सक्तमहैतुकम्। कार्ये सक्तमहैतुकम्। अतत्त्वार्थवदल्पं च। अतत्त्वार्थवदल्पं च। तत्तामसमुदाहृतम्। तत्तामसमुदाहृतम्। नियतं सङ्गरहितम्। नियतं सङ्गरहितम्। अरागद्वेषतः कृतम्। अरागद्वेषतः कृतम्। अफलप्रेप्सुना कर्म। अफलप्रेप्सुना कर्म। यत्तत् सात्विकमुच्यते। यत्तत् सात्विकमुच्यते। यत्तु कामेप्सुना कर्म। यत्तु कामेप्सुना कर्म। साहङ्कारेण वा पुनः। साहङ्कारेण वा पुनः। क्रियते बहुलायासम्। क्रियते बहुलायासम्। तद्राजसमुदाहृतम्। तद्राजसमुदाहृतम्। अनुबन्धं क्षयं हिंसाम्। अनुबन्धं क्षयं हिंसाम्। अनवेक्ष्य च पौरुषम्। अनवेक्ष्य च पौरुषम्। मोहादारभ्यते कर्म। मोहादारभ्यते कर्म। यत्तत्तामसमुच्यते। यत्तत्तामसमुच्यते। मुक्तसङ्गो नहं वादी। मुक्तसङ्गो नहं वादी। धृत्युत्साहसमन्वितः। धृत्युत्साहसमन्वितः। सिद्ध्यसिद्ध्योर्निर्विकारः। सिद्ध्यसिद्ध्योर्निर्विकारः। कर्ता सात्विक उच्यते। कर्ता सात्विक उच्यते। रागी कर्मफलप्रेप्सुः। रागी कर्मफलप्रेप्सुः। लुब्धो हिंसात्मको शुचिः। लुब्धो हिंसात्मको शुचिः। हर्षशोकान्वितः कर्ता। हर्षशोकान्वितः कर्ता। राजसः परिकीर्तितः। राजसः परिकीर्तितः। अयुक्तः प्राकृतः स्तब्धः। अयुक्तः प्राकृतः स्तब्धः। षठो नैष्कृतिकोलसः। षठो नैष्कृतिकोलसः। विषादी दीर्घसूत्री च। विषादी दीर्घसूत्री च। कर्ता तामस उच्यते। कर्ता तामस उच्यते। बुद्धेर्भेदं धृतेश्चैव। बुद्धेर्भेदं धृतेश्चैव। गुणतस्त्रिविधं शृणु। गुणतस्त्रिविधं शृणु। प्रोच्यमानमशेषेण। प्रोच्यमानमशेषेण। पृथक्त्वेन धनञ्जय। पृथक्त्वेन धनञ्जय। प्रवृत्तिं च निवृत्तिं च। प्रवृत्तिं च निवृत्तिं च। कार्याकार्ये भयाभये। कार्याकार्ये भयाभये। बन्धं मोक्षं च या वेत्ति। बन्धं मोक्षं च या वेत्ति। बुद्धिः सा पार्थ सात्विकी। बुद्धिः सा पार्थ सात्विकी। यया धर्ममधर्मं च। यया धर्ममधर्मं च। कार्यं चाकार्यमेव च। कार्यं चाकार्यमेव च। अयथावत् प्रजानाति। अयथावत् प्रजानाति। बुद्धिः सा पार्थ राजसी। बुद्धिः सा पार्थ राजसी। अधर्मं धर्ममिति या। अधर्मं धर्ममिति या। मन्यते तमसा वृता। मन्यते तमसा वृता। सर्वार्थान् विपरीतांश्च। सर्वार्थान् विपरीतांश्च। बुद्धिः सा पार्थ तामसी। बुद्धिः सा पार्थ तामसी। धृत्या यया धारयते। धृत्या यया धारयते। मनः प्राणेन्द्रियक्रियाः। मनः प्राणेन्द्रियक्रियाः। योगेनाव्यभिचारिण्या। योगेनाव्यभिचारिण्या। धृतिः सा पार्थ सात्विकी। धृतिः सा पार्थ सात्विकी। यया तु धर्मकामार्थान्। यया तु धर्मकामार्थान्। धृत्या धारयतेऽर्जुन। धृत्या धारयतेऽर्जुन। प्रसङ्गेन फलाकाङ्क्षी। प्रसङ्गेन फलाकाङ्क्षी। धृतिः सा पार्थ राजसी। धृतिः सा पार्थ राजसी। यया स्वप्नं भयं शोकं। यया स्वप्नं भयं शोकं। विषादं मदमेव च। विषादं मदमेव च। न विमुञ्चति दुर्मेधा। न विमुञ्चति दुर्मेधा। धृतिः सा पार्थ तामसी। धृतिः सा पार्थ तामसी। सुखं त्विदानीं त्रिविधम्। सुखं त्विदानीं त्रिविधम्। शृणु मे भरतर्षभ। शृणु मे भरतर्षभ। अभ्यासात् रमते यत्र। अभ्यासात् रमते यत्र। दुःखान्तं च निगच्छति। दुःखान्तं च निगच्छति। यत्तदग्रे विषमिव। यत्तदग्रे विषमिव। परिणामे मृतोपमम्। परिणामे मृतोपमम्। तत्सुखं सात्विकं प्रोक्तम्। तत्सुखं सात्विकं प्रोक्तम्। आत्मबुद्धिप्रसादजम्। आत्मबुद्धिप्रसादजम्। विषयेन्द्रियसंयोगात्। विषयेन्द्रियसंयोगात्। यत्तदग्रे मृतोपमम्। यत्तदग्रे मृतोपमम्। परिणामे विषमिव। परिणामे विषमिव। तत्सुखं राजसं स्मृतम्। तत्सुखं राजसं स्मृतम्। यदग्रे चानुबन्धे च। यदग्रे चानुबन्धे च। सुखं मोहनमात्मनः। सुखं मोहनमात्मनः। निद्रालस्य प्रमादोत्थम्। निद्रालस्य प्रमादोत्थम्। तत्तामसमुदाहृतम्। तत्तामसमुदाहृतम्। न तदस्ति पृथिव्यां वा। न तदस्ति पृथिव्यां वा। दिवि देवेषु वा पुनः। दिवि देवेषु वा पुनः। सत्त्वं प्रकृतिजैर्मुक्तम्। सत्त्वं प्रकृतिजैर्मुक्तम्। यदेभिः स्यात् त्रिभिर्गुणैः। यदेभिः स्यात् त्रिभिर्गुणैः।